विभीषणकृतं हनुमत्स्तोत्रम् नमो हनुमते तुभ्यं नमो मारुतसूनवे नमः श्रीरामभक्ताय श्यामास्याय च ते नमः नमो वानरवीराय सुग्रीवसख्यकारिणे लङ्काविदाहनार्थाय हेलासागरतारिणे सीताशोकविनाशाय राममुद्राधराय च रावणान्तकुलच्छेदकारिणे ते नमो नमः मेघनादमखध्वंसकारिणे ते नमो नमः अशोकवनविध्वंसकारिणे भयहारिणे वायुपुत्राय वीराय आकाशोदरगामिने वनपालशिरच्छेदलङ्काप्रासादभञ्जिने ज्वलत्कनकवर्णाय दीर्घलाङ्गूलधारिणे सौमित्री जयदायत्रे च रामदूताय ते नमः अक्षस्य वधकर्त्रे च ब्रह्मपाशनिवारिणे लक्ष्मणाङ्गमहाशक्ति घातक्षतविनाशिने रक्षोघ्नाय रिपुघ्नाय भूतघ्नाय च ते नमः ऋक्षवानरवीरौघ प्राणदाय नमो नमः परसैन्यबलघ्नाय शस्त्रास्त्रघ्नाय ते नमः विषघ्नाय द्विषघ्नाय ज्वरघ्नाय च ते नमः महाभयरिपुघ्नाय भक्तत्राणैककारिणे परप्रेमितमन्त्राणां यन्त्राणां स्तम्भकारिणे पयः पाषाणतरण कारणाय नमो नमः बालार्कमण्डलग्रासकारिणे भवतारिणे नखायुधाय भीमाय दन्तायुधधराय च रिपुमायाविनाशाय रामाज्ञालोकरक्षिणे प्रतिग्रामस्थितायाथ रक्षोभूतवधार्थिने करालशैलशस्त्राय धूम्रशस्त्राय ते नमः बालैकब्रह्मचर्याय रुद्रमूर्तिधराय च विहङ्गमाय सर्वाय वज्रदेहाय ते नमः कौपीनवाससेतुभ्यं रामभक्तिरताय च दक्षिणाशाभास्कराय शतचन्द्रोदयात्मने कृत्याक्षतव्यथाघ्नाय सर्वक्लेशहराय च स्वाम्याज्ञापार्थसंग्राम संख्ये संजयधारिणे भक्तान्तदिव्यवादेषु संग्रामे जयदायिने किल कीलाबभूकोच्चारघोरशब्दकराय च सर्पाग्निव्याधिसंस्तम्भकारिणे वनचारिणे सदा वनफलाहार संतृप्ताय विशेषतः महार्णवशिलाबद्ध सेतुबन्धाय ते नमः वादे विवादे संग्रामे भये घोरे महावने सिंहव्याघ्रादिचौरेभ्यः स्तोत्रपाठाद्भयं नहि दिव्ये भूतभये व्याधौ विषे स्थावरजङ्गमे राजशस्त्रभये चोग्रे
तथा ग्रहभयेषु च जले सर्वे महावृष्टौ दुर्भिक्षे प्राणसंलवे पठे स्तोत्रं प्रमुच्येत भयेभ्यः सर्वतो नरः तस्य क्वापि भयं नास्ति हनुमस्तव पाठतः सर्वदा वैत्रिकालं च पठनीयमिमं स्तवं सर्वान् कामनवाप्नोति नात्र कार्यविचारणा विभीषणकृतं स्तोत्रं ताक्ष्णेन समुद्रीरितं ये पठिष्यन्ति भक्त्या वै सिद्ध्यस्तत्करे स्थिताः इति श्री सुदर्शन संहितायां विभीषण गरुण संवादे विभीषणः कृतं हनुमत्स्तोत्रं सम्पूर्णम्।